बालकः खादति। बालकः किं खादति? बालकः फलं खादति। बालकः फलं खादति। सम्यक्। एवमेव अत्र नपुंसकलिङ्गे द्वितीया विभक्तेः प्रयोगः अस्ति। बालिका मन्दिरं तु प्रथमा विभक्त्यां तथा च द्वितीया विभक्त्यां समानमेव रूपं चलति। मन्दिरं मन्दिरे मन्दिराणि, मन्दिरं मन्दिरे मन्दिराणि, गृहं गृहे गृहाणि, गृहं गृहे गृहाणि, फलं फले फलानि, शाकं शाके शाकानि। एवमेव तत्र रूपाणि चलन्ति न। तर्हि एकमेकं वयं वाक्यं वदिष्यामः। बालिका कुत्र पश्यति अथवा न, बालिका कं पश्यति? अत्र तु सम्यक् किमेव भविष्यति। किं के कानि, किं के कानि? आम्, नपुंसकलिङ्गे किमेव। बालिका किं पश्यति? बालिका मन्दिरं पश्यति। बालिका किं पश्यति? विवेक महोदय भवान् वदतु अग्रिमं वाक्यं। बालिका पुष्पं पश्यति। एवमेव नवीनं वाक्यं निर्माय वदन्तु न। पुरातनम् एतद् न। गीता महोदय। बालिका सोपानं पश्यति। गायत्री महोदय। रंगा महोदय। बालिका किम? बालिका सङ्गणकं पश्यति। बालिका सङ्गणकं पश्यति। शोभनम्, उत्तमम्। अग्रिमे वदिष्यति अमृतेश्वरी महोदय। बालिका मन्दिरं पश्यति। बालिका मन्दिरं पश्यति अत्र तु अभवत्। अत्र कर्तृपदस्य भिन्नं नाम कुर्वन्तु अथवा पश्यति स्थाने द्वितीयायाः क्रियायाः प्रयोगं कुर्वन्तु न। आमां बालिका चित्रं लिखति। बालिका चित्रं लिखति। अस्तु, गायत्री महोदय लिखति बालिका बालकं पश्यति। अस्तु, एवं न करणीयं किन्तु। श्वेता महोदय। श्वेता महोदय। बालिका द्राक्षाफलं खादति। बालिका द्राक्षाफलं खादति। शोभनम्। उन्नति रावल महोदय। अहं पुस्तकं पठामि। सम्यक्, पुस्तकं पठामि। विशुकुमार ज्योतिषी महोदय अद्यापि वदिष्यति अथवा मौनेनैव? अहं यथा गतवर्षात् पाठयन् अस्मि ऑनलाइन कक्षायां, नाम ततः पूर्वमपि, किन्तु संस्थानेन योजितः गतवर्षे एव। तो यः न वदति इदानीं यावत् तस्य भाषायां विकासः नास्ति। प्रायः ये प्रतिवारं कक्षायाम् आगच्छन्ति किन्तु ते 30 पर्यन्तमपि अङ्कान् स्वीकर्तुं न शक्नुवन्ति। अथवा त्यजतु, अङ्काः तु प्राप्तवन्तः, अङ्कान् प्राप्तवन्तः ते, किन्तु भाषायां तेषां विकासः नास्ति, अशुद्धमेव वदन्ति। तर्हि यावत् पर्यन्तं न वदिष्यन्ति तावत् पर्यन्तम् आवश्यकं नास्ति। ममापि भाषायां मध्ये मध्ये स्खलनं भवति, दोषः भवति। दोषः तु भविष्यति एव। न सर्वः सर्वं जानाति, सर्वज्ञो नास्ति कश्चन। दोषः न भविष्यति चेत् भगवान् एव संज्ञा, यतोहि दोषरहितः सः ब्रह्मैव। अतः दोषविषये न चिन्तयामः, वाक्यानि वदामः। गीता महोदय। उपनेत्रं पश्यति। गीता उपनेत्रं पश्यति। पश्यतु, गीता महोदय प्रायः निरन्तरं वाक्यं वदति। अहमेव अवसरं न ददामि, केवलं भवतां कृते यत् भवन्तः अपि वदन्तु तदर्थम्। आरम्भे तस्यै एतदर्थं ददामि यतोहि एषा सम्यक् वदिष्यति, तर्हि अवगमनं भवति न, अन्ये अपि वक्तुं शक्नुवन्ति। तर्हि भवन्तः वाक्यानि न वदिष्यन्ति चेत् विकासः न भविष्यति। विकासः भवेत् तदर्थं वाक्यं वक्तव्यम्। अस्तु। तर्हि अग्रे वदिष्यति रंगा महोदय। आमाम्, अन्यवाक्यानि एव वदतु। मम पौत्री चलनचित्रं किं महोदय? मम पौत्री चलनचित्रं पश्यति।
अस्तु शोभनम् पौत्री चलचित्रं पश्यति चलनचित्रं पश्यति अस्तु विवेक महोदय रमा खगानि पश्यति रमा खगानि पश्यति केवलं पश्यति एव न क्रीडति हसति गायति लिखति न गच्छति पिबति एतत् सर्वमपि क्रियापदं वक्तुं शक्नुवन्ति क्रियापदानि श्वेता शुक्ला महोदय तन्मय महोदय अन्तिमं वाक्यं वदतु अनन्तरम् अग्रे चलिष्यामः राधिका नृत्यं नृत्यति हाँ इदानीम् इडामले न वदति का समस्या इडामले किम् अभवत् महोदय अत्र सन्धारि समस्या ओ अस्तु ध्वनिः अपि इदानीं तु ध्वनिः आगच्छति इदानीं तु ध्वनिः आगच्छति किन्तु अधो केवलं ध्वनिः आगच्छति फलकं न दृश्यते अरे तो ध्वनि श्रूयते न तदनुगुणमेव वदतु द्वितीयायाः प्रयोगं नपुंसकलिङ्गस्य अनिमा साहू महोदय वदति तदा कदा ध्वनिः अपि अस्तु तर्हि अनिमा साहू महोदय भवती वदतु माता अन्नं पचति माता अन्नं पचति अस्तु शोभनम् अग्रे चलिष्यामः वयम् अत्र द्वितीया विभक्तेः त्रिषु वचनेषु वाक्यानि सन्ति यथा हलं हलं हले हलानि पुस्तकं पुस्तकं पुस्तके पुस्तकानि गृहं गृहं गृहे गृहाणि भाषणं भाषणं भाषणे भाषणानि शाकं शाकं शाके शाकानि एवमेव अत्र भविष्यन्ति द्वितीया विभक्त्याम् तर्हि भवन्तः एकम् एकं वाक्यं अत्र वक्तुं शक्नुवन्ति अथवा पूर्वम् इदानीं तु अभ्यासमेव कुर्वन्तु त्रिषु वचनेषु वाक्यम् अनन्तरं कः वदिष्यति अमृतेश्वरी महोदय आं महोदय पुस्तकं पुस्तके पुस्तकानि चित्रं चित्रं चित्रे चित्राणि अनिमा साहू महोदय वस्त्रं वस्त्रे वस्त्राणि श्वेता महोदय तन्मय महोदय फलकं फलके फलकानि विवेक चिंतन पिञ्जं पिञ्जे पिञ्जानि पिञ्जः भवति तत्र न तत्र तु पिञ्जं पिञ्जौ पिञ्जान् इति भविष्यति द्वितीया विभक्ति किम् पिञ्जः पुल्लिङ्ग् शब्दः अस्ति न महोदय? आम् आम् तदेव वदामि यत् पिञ्जः इति पुल्लिङ्ग् शब्दः पिञ्जः पिञ्जं न भवति अतः तस्य रूपं चलिष्यति पिञ्जं पिञ्जौ पिञ्जान् पुल्लिङ्गवत् श्वेता शुक्ला महोदय कार्यानं कार्याने कार्यान् कार्यानानि कारयानं कारयाने कार्यानानि अस्तु इदानीं प्रायः भवन्तः ज्ञातवन्तः तर्हि एकम् एकं वाक्यं वदिष्यामः यथा सः पुस्तकं पठति सः अथवा सा मह्यं पुस्तके ददाति सा मह्यं पुस्तके ददाति अथवा केवलं सा पुस्तकं पुस्तके ददाति यतोहि अत्र तु द्विवचनं ददाति यः क्रिया तस्य तु एकः एव अतः ददाति एव न सः सा पुस्तके ददाति अग्रिमं वाक्यं ते पुस्तकानि पठन्ति ते पुस्तकानि पठन्ति अत्र त्रिषु वचनेषु अभवत् एकवचने द्विवचने बहुवचने एवमेव एकं किमपि शब्दं स्वीकरिष्यन्ति अनन्तरं त्रिषु वचनेषु वदिष्यन्ति अस्तु तर्हि कः वदिष्यति
गीता महोदय। अहं त्वाम् उत्तरं पृच्छामि। सम्यक् किन्तु नाम किमस्ति यत्र द्वितीया विभक्तेः नपुंसकलिङ्गस्य प्रयोगः करणीयः। तस्मिन्नपि मन्ये तत्र तु अपादानं भवेत् न त्वत्तः। अहं त्वाम् उत्तरं पृच्छामि। त्वाम् उत्तरं पृच्छामि। अस्तु। अनिमा साहू महोदय। बालकः वाक्यं वदति। बालकः वाक्यं वदति। हाँ, इदानीं समीचीनम्। एवमेव एकमेकम् एकवचने द्विवचने बहुवचने च वाक्यानि वक्तुं शक्नुवन्ति। अग्रिमे वदिष्यति श्वेता शुक्ला महोदय। बालकः उद्यानं गच्छति। बालकः उद्यानं गच्छति। सम्यक्। उद्यानमपि नपुंसकलिङ्गे। गायत्री चौधरी महोदय। मीरा वातायनम् उद्घाटयति। मीरा वातायनम् उद्घाटयति। अस्तु। मीरा वातायने उद्घाटयति। मीरा वातायनानि उद्घाटयति। सम्यक्। शोभनम्। विवेक महोदय। रामः फलकं पश्यति। अग्रे। रामः फलके पश्यति। फलके खगे पश्यति भी हो सकता है। तत्र तु खगः भवति न, तर्हि खगौ भविष्यति। रामः खगौ पश्यति। आम्। रामः फलकानि पश्यति। रामः फलकानि पश्यति। सम्यक्। शोभनं। रङ्गा महोदय। सुधाखण्डः तत्र भवति, अतः सुधाखण्डं। द्वितीया विभक्तेः वाक्यमस्ति किन्तु नपुंसकलिङ्गस्य न। चलतु, अभ्यासः अस्ति। सम्यक्, समीचीनमेव। रमा महोदय। नमस्ते महोदय। चित्रकारः चित्रं रचयति। चित्रकारः चित्रे रचयति। चित्रकारः चित्राणि रचयन्। चित्रकाराः चित्राणि रचयन्ति। चित्रकाराः भविष्यति चेत् रचयन्ति। चित्रकारः अस्ति चेत् चित्रकार एकवचनमेव उक्तम्। अस्तु। चित्रकारः चित्राणि रचयति। सम्यक्। धन्यवादः। शोभनम्। किञ्चित् विलम्बेन अद्य वर्गः आरम्भम् अभवत् वा? आमामां सूचना आसीत्। अहम् आरम्भतः प्रयत्नं कृत्वा अनन्तरं गतवती। न किमस्ति, अद्य मम यानम् आसीत्। अहं समयं दृष्ट्वा 5:30 यानं कृतवान् आसम्। इतोपि यानम् आसीत् एकं 6 वादने, एकं 7 वादने। 5:30 यत् प्रापयति स्म तदेव कृतवान्, येन समयेन 1 घण्टा विलम्बेन अपि भवति चेत् अहं प्राप्स्यामि। इदानीमपि भवान् प्रयाणे अस्ति वा? अहं 23 दिनाङ्के एव प्रकोष्ठं प्राप्स्यामि। नाम इदानीं प्रयागराजे अस्मि। अद्य अथवा श्वः स्वग्रामं गमिष्यामि, स्वगृहम्। अनन्तरं ततः एव बौद्धिकसत्रं भविष्यति। अनन्तरं पुनश्च 23 दिनाङ्के यदि अद्य एवमपि भवितुं शक्नोति यत् काशीं गच्छामि, भगवतः बाबा यदि आह्वयति महाकालः। तर्हि काशी विश्वनाथस्य दर्शनं करिष्यामि। अनन्तरं पुनः यदि तत् अद्य गमिष्यामि चेत् श्वः ग्रामं ततः एव काशीतः। अनन्तरं परश्वः आगमिष्यामि, यतोहि प्रापरश्वः मम यानमस्ति प्रातःकालतः। तर्हि इयमेव अस्ति मम एतत् सर्वं योजना। चलतु अग्रे चलिष्यामः। सगुणा महोदय, भवती वाक्यं वदतु। भावेश महोदय। आं महोदय। वदतु महोदय। वैद्यः औषधं ददति।
वैद्यः औषधं ददाति। ददाति। आं अस्तु। महोदय। भावेश महोदय। शिक्षकः ज्ञानं ददाति। शिक्षकः ज्ञानं ददाति। अरुन्धति बनर्जी महोदय। जनः संगणकं क्रीणाति। जनः संगणकं क्रीणाति। क्रीणाति। जनः संगणके क्रीणाति। जनः संगणकानि क्रीणाति। जनाः संगणकं क्रीडन्ति। क्रीणाति न अनन्तरं बहुवचने तत्र जनाः संगणकानि क्रीणन्ति। क्रीडन्ति। सम्यक्। तत्र एका श्वेता महोदय पृष्टवती पहन्ति है न, धारयति। समीचीनमेव। सीता अङ्गुलीयकं धारयति। आम्। चलतु अग्रे। धापु चौधरी। हाँ महोदय। अहं द्वारम् उद्घाटयामि। उद्घाटयतु। इतोपि अत्र तु एवम् अभवत् यत् परश्वः मेट्रो यानेन गच्छन् आसम् देहल्यां। मम स्यूतः पतितः, तस्मात् सङ्गणके यत् उद्घाटनं भवति तत्रापि किञ्चित् दोषः जातः। किन्तु ह्यः किमासीत्, आदिनं मध्याह्नकालात् अटनमेव अभवत्। सायङ्काले प्राप्तवान्, किञ्चित् भोजनादिकं कृत्वा पुनः प्रस्थितवान्। यानमासीत्, यानं घण्टाद्वय विलम्बेन। तु एवमेव यात्रा एव चलति मम। मीना महोदय, भवती वदतु वाक्यं। वदामि। वदतु। भगिनी नाटकं पश्यति। भगिनी नाटके पश्यतः। भगिनी नाटकानि पश्यन्ति। तत्र भगिनी नाटकानि पश्यन्ति इति न, भगिनी नाटकं पश्यति। भगिन्यौ नाटके पश्यतः। भगिन्यः नाटकानि पश्यन्ति। यदि तत्र क्रियापदे बहुवचनम्, एकवचनं, द्विवचनं, बहुवचनं कर्तुम् इच्छति तदा कर्तृपदेपि तथैव भविष्यति। मीना महोदय। अहं प्रवासं करोमि। जनाः प्रवासे कुरुतः। जनाः बालकौ प्रवासे कुरुतः। जनाः प्रवासं कुर्वन्ति। जनाः प्रवासं कुर्वन्ति। अस्तु, चलतु अग्रे चलिष्यामः। प्रायः एतत् सर्वं जातमेव आसीत्, वारं वारं न जाने किमर्थम् अत्र आगच्छति। न जातं तु आसीत् एव पूर्वं। चतुर्थी पञ्चमी विभक्तिश्च। अत्र अकारान्तपुल्लिङ्गस्य चतुर्थी विभक्तौ किं भवति, पञ्चमी विभक्तौ किं भवति। सर्वप्रथमं वयं चतुर्थी विभक्ति विषये पश्यामः। तर्हि यथा एकवचने भवति रामः रामाय, चषकः चषकाय, बालकः बालकाय, छात्रः छात्राय, वृक्षः वृक्षाय, हस्तः हस्ताय, दीपः दीपाय। न अग्रे द्विवचने किं आय इति चिन्तयन्तु, एकवचने भवति आय। द्विवचने भ्याम अथवा आभ्यां। न वृक्ष वृक्षाभ्यां, राम रामाभ्यां, बालक बालकाभ्यां, छात्र छात्राभ्यां, बाल बालाभ्यां। अग्रे एभ्यः इति भवति बहुवचने। तर्हि रामः रामेभ्यः, चषकः चषकेभ्यः, बालकः बालकेभ्यः, छात्रः छात्रेभ्यः, वृक्षः वृक्षेभ्यः, हस्तः हस्तेभ्यः। एवमेव अत्र रूपाणि चलन्ति। न तर्हि अहम् एकम् एकं पदं वदामि, भवत्सु यः कोऽपि अथवा स्वयमेव यदि कोऽपि वक्तुम् इच्छति चेत् तदपि वक्तुं शक्नोति। तर्हि स्वयमेव वदिष्यन्ति अथवा अहं वदामि। गीता महोदय। घटः घटाय घटाभ्यां घटेभ्यः। घटाय घटाभ्यां घटेभ्यः। अनिमा साहू महोदय।
चषकाय चषकाभ्यां चषकद्भ्यः चमसः अस्ति चिन्तयतु भवत्याः पार्श्वे अमुदे चमसः चमसाय चमसाभ्यां चमसद्भ्यः अग्रे वदिष्यति अमृतेश्वरी महोदय तु उक्तवती अच्छा अमृतेश्वरी महोदय भवती हाँ न उक्तवती न तर्हि भवती वदतु हंसः हंसः हंसाय हंसाभ्यां हंसेभ्यः अनुष्ठा वर्मा भवत्याः पार्श्वे शब्दः अस्ति गजः अस्तु अरुन्धति बनर्जी महोदय गजः गजाय गजाभ्यां गजेभ्यः भावेश महोदय उष्ट्रः उष्ट्राय उष्ट्रेभ्यः विचिन्त्य वदतु अत्र तु दृश्यते अपि केवलं किञ्चित् ज्ञानं करणीयं धापु चौधरी भवती वदतु उष्ट्रः उष्ट्राय उष्ट्राभ्यां उष्ट्रेभ्यः यदि इडामले इदानीम् अन्तर्जालः भवत्याः समीचीनं तदा वदतु भवती लेखकः यदि समीचीनम् अस्ति तर्हि नास्ति चेत् अग्रे चलामि गायत्री महोदय लेखकः लेखकाय लेखकाभ्यां लेखकेभ्यः अन्तिमरूपेण वदिष्यति सेजल मोदी महोदय भवती वदतु नायकः उन्नति रावल महोदय नायकाय नायकाभ्यां नायकेभ्यः आम् अत्र किमस्ति अत्र भवन्तः यथा जानन्ति चतुर्थी विभक्तेः प्रयोगः भवति नमः प्रयोगे यथा रामाय नमः इंद्राय नमः बालकाय नमः शिक्षकाय नमः छात्राय नमः नमः स्वस्ति स्वाहा स्वधा यदि कस्मै अपि आशीर्वादं ददति न तदापि तत्र चतुर्थी विभक्तेः प्रयोगः भविष्यति स्वस्ति न स्वस्ति भवते तत्र साहित्येषु प्रयोगः दृश्यते न स्वस्ति भवत्यै तर्हि अत्रापि एवमपि प्रयोगं कर्तुं शक्नुवन्ति अत्र अस्ति पंचमी विभक्तेः प्रायः पूर्वं यत् पठितवन्तः अत्र केवलं रूपाणाम् अध्ययनं करणीयम् अनेन वाक्यानि समीचीनानि भवन्ति न कुत्र एकवचने द्विवचने बहुवचने कस्मिन् कस्यां विभक्तौ च तत्र भवति विभक्त्याम् एतत् सर्वं ज्ञानं भवति विभक्ति इत्यस्य किमस्ति रूपद्वयं चलति न अतः तत्र विभक्तौ अपि भवति विभक्त्याम् अपि भवति अतः अन्यत् किमपि न चिन्तयन्तु यदा कदा यत् किमपि मुखात् निस्सरति तदा तदेव वदामि अत्र पंचमी विभक्तेः एकवचनं द्विवचनं बहुवचनं च यथा राम इत्यस्य रामात् रामाभ्यां रामेभ्यः इदानीम् अहं प्रातिपदिकं वदामि भवन्तः त्रिषु वचनेषु पंचमी विभक्ते परिवर्त्य लिखितमस्ति तद् वदन्तु चषक चषकाभ्यां चषकेभ्यः बालक बालकात् बालकाभ्यां बालकेभ्यः छात्र छात्राभ्यां छात्रेभ्यः वृक्ष वृक्षाभ्यां वृक्षेभ्यः हस्त कर्ण चमस किम हाँ अग्रे चलामः
यदि तत्र इकारान्तः भवति उकारान्तः भवति तदा किं रूपं चलिष्यति इति वयं द्रक्ष्यामः। यदि इकारान्तः भवति तदा अये इति योजनं भवति इकारान्ते। न रव अस्ति इकारं त्यक्त्वा, इकार हटा देंगे तो रव बचेगा, उसमें अये जोड़ देंगे तो रवये, कवि कवये, हरि हरये, मुनि मुनये। न एवं प्रकारेण अत्र इतोपि पश्यामः तदा विधि विधये, न विधि तु स्त्रीलिङ्गे अभवत्। अत्र एक निमेष, हाँ, मुनि मुनये, कवि कवये, हरि हरये। अत्र पश्यन्तु अये इति योजनं भवति, भ्याम् इति योजयित्वा द्विवचने भवति, तर्हि तत्र तु मन्ये समस्या एव नास्ति। रविभ्यां कवि कविभ्यां, ऋषि ऋषिभ्यां, कपि कपिभ्यां, भूपति भूपतिभ्यां, अतिथि अतिथिभ्यां, जलधि जलधिभ्यां, अग्नि अग्निभ्यां, पाणि पाणिभ्यां, मणि मणिभ्यां, रवि रविभ्यां। एवमेव तत्र चलन्ति। बहुवचने चलति भ्यः योजनं कृत्वा, यथा रवि रविभ्यः, कवि कविभ्यः, पति पतिभ्यः, सखि सखिभ्यः, हरि हरिभ्यः, अतिथि अतिथिभ्यः, गिरि गिरिभ्यः, पाणि पाणिभ्यः, रवि रविभ्यः, राशि राशिभ्यः। एवमेव अत्र वाक्यानि भविष्यन्ति। अग्रे भवति उकारान्तः। तर्हि उकारान्ते तत्र भवति नाम यथा गुरु, अत्र अये स्थाने अवे इति योजना भवति। यथा गुरु, रकारम् उकारं त्यक्त्वा केवलं रकार गुरु इति भवति, तस्मिन् अवे योजयन्तु। गुरवे, भानु भानवे, बिन्दु बिन्दवे, रिपु रिपवे, वायु वायवे, विष्णु विष्णवे, शंभु शंभवे, शिशु शिशवे। तत्र प्रायः वैदिकाः ये सन्ति अथवा हवन् इत्यादिकं भवति तदा श्रुतवन्तः स्मः वयं यत् गुरवे विष्णवे नमः, शंभवे नमः, न इंद्राय नमः। तत्र तु अकारान्ते भवति, किन्तु अत्र विष्णवे शंभवे न एतत् सर्वं प्रभवे प्रभवे तत्र इति आगच्छति श्री विष्णु सहस्रनाम स्तोत्र मध्ये। प्रभवे विष्णवे प्रभ विष्णवे एवं कृत्वा तर्हि उकारान्ते एवं भवति। द्विवचने तथैव भ्यां भ्यां योजयित्वा गुरु गुरुभ्यां, भानु भानुभ्यां, विष्णु विष्णुभ्यां, शंभु शंभुभ्यां। बहुवचने भ्यः एव, गुरु गुरुभ्यः, भानु भानुभ्यः, शंभु शंभुभ्यः, शत्रु शत्रुभ्यः, विष्णु विष्णुभ्यः। ज्ञानम् अभवत् सर्वेषाम्? यथा तत्र एकमेकं तर्हि वाक्यं वदिष्यामः वयं, यत् यथा मुनये पुरस्कारं ददाति अथवा रवये नमः। एवमेव एकम् एकं वाक्यं भानवे नमः, विष्णवे नमः। तत्र चतुर्थी विभक्तेः एकवचनं यदस्ति एतस्मिन् एकम् एकं वाक्यं वदामः। तर्हि वदन्तु भवन्तः। गुरवे नमः। गुरवे नमः। अस्तु, शोभनम्। हाँ, गायत्री महोदय। इंदु इंदवे नमः, इंदुभ्यां नमः, इंदुभ्यः नमः होगा ना बहुवचन द्विवचन में भी। हाँ, इंदु, इंदवे
इन्दवे नमः हाँ इन्दुभ्यां नमः हम्म। इन्दुभ्यः नमः हाँ इन्दुभ्यः नमः शोभनं नमः तु नाम पदमस्ति न तु पदं तत्र तथैव भवति नमः रोचते न इत्यादिकं यत् सः तर्हि जनैः सह अथवा जनेन सह न युवकेन सह अथवा युवकैः सह समानमेव तत्सर्वं समानमेव भवति केवलं तत्र एकवचने द्विवचने बहुवचने यथा अस्ति तथा परिवर्तनं कृत्वा वक्तव्यं भवति यदि ऋषि अस्ति ऋषयो रोचते ऋषिभ्यां रोचते हाँ सम्यक् ऋषि ऋषये ऋषिभ्यां ऋषिभ्यः हाँ अग्रे वदिष्यति अमृतेश्वरी महोदय अग्नये नमः अग्निभ्यां नमः अग्निभ्यः नमः हाँ रंगा महोदय रवये नमः रविभ्यां नमः रविभ्यां नमः रविभ्यः नमः तन्मय महोदय मुरारये नमः मुरारिभ्यां नमः मुरारिभ्यः नमः मुरारये न मुरारये नमः मुरारिभ्यां नमः मुरारिभ्यः नमः अस्तु विवेक महोदय महोदय शशि का ससये नमः बनेगा हाँ शशये ससये नमः शशिभ्यां नमः शशिभ्यः नमः जयंत महोदय रोचते इति अपि प्रयोगं कर्तुं शक्नुवन्ति क्रुध्यति न ईर्ष्यति द्रुह्यति मित्राय नमः मित्राय नमः इतोपि नमः स्थाने स्वस्ति स्वधा अलम वषट् एतेषामपि योगं कर्तुं शक्नुवन्ति तन्मय मंगरोलिया महोदय अलम् इति चतुर्थी विभक्ति मध्ये कथम् आगमीयं भवति अहं क्रिया एव चिन्तितवती चतुर्थी मध्ये कथम् आगमीयम् अलम नमः स्वस्ति स्वाहा स्वधा अलम वषट् योगाच्च न तत्र कोलाहल तत्र तु अलम योगे मन्ये अलम कोलाहलेन तृतीया विभक्तिः अपि भवति तृतीया एव अलम् कोलाहलेन हाँ। अलम् जल्पनेन आम् चतुर्थी विभक्तेः तत्र उदाहरणं मयापि द्रष्टव्यं भविष्यति एक बारं दृष्ट्वा वदामि किमस्ति अहं मम स्वभावः अस्ति यत् असम्यक् न वदामि अशुद्धम् अतः इदानीं यत् स्मरणे न आयाति तत् किम् उदाहरणं तत्र लिखितम् अस्ति हाँ एक बारं भवती सन्देशं करोतु द्वितीयम् इतोपि मम रात्रि विषये यद् उक्तवान् आसम् स्मरणे अस्ति किन्तु प्रकोष्ठं न प्राप्तवान् अतः तस्य उदाहरणं पूर्वकं सर्वं न प्रेषितवान् प्राप्स्यामि अनन्तरं दृष्ट्वा अहं प्रेषयिष्यामि सेजल महोदय पितृभ्यः स्वाहा पितृभ्यः स्वाहा अस्तु शोभनम् अनिमा साहू महोदय शिशवे रचते शिशुभ्यां रचते शिशुभ्य रचन्ति शिशवे शिशुभ्यां शिशुभ्यः अस्तु अग्रे चलामः अत्र सत्रि प्रत्ययस्य प्रयोगः भवति क्रियायाः निरन्तरतां दर्शयितुं धातुना सह सत्रि प्रत्ययस्य प्रयोगो क्रियते परस्मैपदी धातुभ्यः सत्रि प्रत्ययः युज्यते यत्र क्रियायाः निरन्तरता भवति न तत्र सत्रि प्रत्ययस्य प्रयोगः यथा आरंभिके काले वदन्ति वह जा रहा है वह जाता है द्वयोः वाक्यम् एकमेव सः गच्छति किन्तु यदा किञ्चित् प्रौढत्वम् आगच्छति तदा भाषायां तदा तस्य कण्टिन्यूअस् टेन्स् इत्यस्य प्रयोगं करिष्यामः तदा तत्र भविष्यति सत्रि प्रत्ययस्य प्रयोगः
सत्य प्रत्ययः सत् परस्मैपदी धातुभ्यः एव धातुभिः साकमेव धातुभिः एव भवति। सत्य प्रत्ययः परस्मैपदी धातुभिः एव भवति। यथा अत्र पठ धातुः अस्ति परस्मैपदी, अत्र सत्र प्रत्ययः प्रत्ययस्य योजनं भविष्यति। किन्तु यदि तत्रैव एद धातुः अस्ति अथवा अन्यत् किमपि अस्ति तत् आत्मनेपदी धातुः न, तदा तत्र सत्र प्रत्ययस्य प्रयोगः न भविष्यति। सत्र प्रत्ययस्य प्रयोगः भवति तदा यथा सत्री अस्ति अत्र, तर्हि शकार लशक्को सद्यते लशक्को तद्यते इत्यनेन शकारस्य ऋकारस्य अपि एकं सूत्रं किमस्ति, तेन लोपः भवति, अनन्तरम् अत एव अवशिष्टं भवति अत। तर्हि अस्य त्रिषु लिङ्गेषु रूपं चलति। यथा पठ सत्री अस्ति, अत्र पठ धातुः अत इति अवशिष्टं भवति, तदा भवति मूलशब्दः पठत् इति निर्मितः भवति। अनन्तरम् अस्य त्रिषु लिङ्गेषु रूपाणि चलन्ति। यथा पठन् पठन्ति पठत्, पठत् इति नपुंसकलिङ्गे, पठन् इति पुल्लिङ्गे, पठन्ति इति स्त्रीलिङ्गे। यथा अत्र अधः दत्तमस्ति विशेषणत्वात् अस्य रूपाणि त्रिषु लिङ्गेषु त्रिषु वचनेषु सर्वासु विभक्तिषु च भवन्ति। यतोहि विशेषणस्य यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य। अनेन श्लोकानुसारेण तत्र परिवर्तनं सर्वेषु लिङ्गेषु सर्वेषु वचनेषु सर्वासु विभक्तिषु भवति प्रयोगः। अत्र पश्यामः, पुल्लिङ्गे पठन्, स्त्रीलिङ्गे पठन्ति, नपुंसकलिङ्गे पठत् उक्तवान् एव। अत्र रूपाणि प्रथम अविभक्तौ त्रिषु लिङ्गेषु कथं चलन्ति इति वयं पश्यामः। किमस्ति पुल्लिङ्गे तत्र पठन् इति हलन्तशब्दवत् चलति। तर्हि पठन् पठन्तौ पठन्तः, यथा भगवत् शब्दस्य चलति रूपं भगवान् भगवन्तौ भगवन्तः, जगत् जगत् जगतौ जगतः, भवत् शब्दस्य भवान् भवन्तौ भवन्तः। तथैव अत्र पठत् इत्यस्य रूपं चलति पठन् पठन्तौ पठन्तः। अग्रे मे अस्ति स्त्रीलिङ्गे भवति पठन्ति, पठन्ति अनेनैव ज्ञानं भवति यत् दीर्घ ईकारान्तः, ईकारान्ति स्त्रीलिङ्गशब्दः। यथा नदी नद्यौ नद्यः, तथैव पठन्ति पठन्त्यौ पठन्त्यः, लिखन्ति लिखन्त्यौ लिखन्त्यः, गायन्ति गायन्त्यौ गायन्त्यः। पुनश्च अस्ति नपुंसकलिङ्गं। नपुंसकलिङ्गे तु पठत् मूलशब्दः यथा भवति तथैव भवति। यतः पठत् पठति पठन्ति। अब अत्र पश्यन्तु, अधुना सः पठन्ति लिखन्ति, यदि तत्र अथवा ते पठन्ति लिखन्ति, वे पढ़ते हुए लिख रहे हैं इति वाक्यम् अस्ति न। तर्हि अत्र पश्यन्तु कथम् अभवत्, पठन्ति, अत्र बहुवचने अभवत् पठन्ति। अतः एतत् सर्वं ध्यानेन अत्र सत्र प्रत्ययस्य प्रयोगः अभवत् अथवा तत्र लट् लकारस्य बहुवचनम् अस्ति इति सर्वं ज्ञातव्यं। पठन् इत्युक्ते पठनकाले, नाम तस्मिन् समये कार्ये निरन्तरता भवति, सततरूपेण चलति। यथा छात्रः पठन् लिखति, छात्रः पठति लिखति, तर्हि पठति इत्युक्ते पठन् अपि अस्ति, तस्मिन्नेव काले लेखनमपि करोति न, नाम पठनस्य निरन्तरता अस्ति, अनन्तरं सः लिखति। अतः छात्रः पठन् लिखति। बालः लिखन् शृणोति, बालकः लिखति शृणोति, तर्हि बालः लिखन् शृणोति इति। एवमेव अत्र वाक्यानि दत्तानि सन्ति। भवन्तः अत्र त्रिषु वचनेषु एकमेकं वाक्यं वदन्तु। यथा छात्रः पठन् लिखति, छात्रौ पठन्तौ लिखतः, छात्राः पठन्तः लिखन्ति। अत्र एवं लिखितमस्ति, भवन्तः एतस्य अनुसारं किञ्चित् परिवर्तनं कृत्वा अपि वक्तुं शक्नुवन्ति, अथवा आरम्भिके काले एतदपि वक्तुं शक्नुवन्ति, यथा इच्छा।
तर्हि वदन्तु गीता महोदय। यथा अहमेव वदामि, बालकः खादन् पिबति। बालकः उक्तवान् आसं न? हा, तर्हि बालकौ खादन्तौ पिबतः, बालकाः खादन्तः पिबन्ति। गीता महोदय वदतु। छात्रः हसन् लिखति, छात्रौ हसन्तौ लिखतः, छात्राः हसन्तः लिखन्ति। अग्रे रमा महोदय। जननी पाकं कुर्वन् पचन्ति श्लोकं वदति। जनन्यौ पाकं कुर्वन्ति वदतः। जनन्यः पाकं कुर्वन्ति कुर्वत्यः वा श्लोकं वदन्ति। हाँ, अत्र किम् अस्ति? आवधेयम् अत्र अस्ति, नाम अस्मिन् विषये ध्यानं दातव्यम्। पुल्लिङ्गे समस्या नास्ति। ति प्रत्ययतः पूर्वं स्त्रीलिङ्गस्य अयं नियमः अस्ति कश्चन, यत् ति प्रत्ययतः पूर्वं ह्रस्वाकारः अस्ति चेत् स्त्रीलिङ्गे नकारः नुम् इति करणीयः भवति। यथा पश्यामः, पठ धातुः अस्ति, अत्र तिप् प्रत्ययः योजितः, तर्हि अभवत् पठति। पठ धातौ किमस्ति? तिप् प्रत्ययतः पूर्वं किमस्ति? अकारः, पठति अस्ति न? ठकारे अकारः अस्ति, ह्रस्वाकारः अस्ति, अतः नकारः करणीयः, तर्हि पठन्ति, अन्ति इति भविष्यति, पठन्ति। किन्तु यदि अकारं त्यक्त्वा, अकारम् इत्युक्ते आकारः अपि न भवेत्, ह्रस्वाकारः अत्र स्पष्टरूपेण लिखितमस्ति, तर्हि यदि अन्यः कोऽपि स्वरः भवति, यथा आ, इ, ई, उ, उ, ए, उ, ऐ, औ इत्यादयः न, तदा किं भवति? तत्र नकारः न करणीयः भवति। करोति इति अस्ति क्री धातुः न, तर्हि करोति, तर्हि तितः पूर्वं किम् अस्ति? ओ, ओकारः। ओकारः अस्ति, यतः नुम् अत्र न भविष्यति, तर्हि किं भविष्यति? कुर्वति। तर्हि कुर्वति, कुर्वत्यौ, कुर्वत्यः। ज्ञातवन्तः? महोदय उसमें कुर्बन बनेगा ना पत्ती में? किसमें? न न न, करोति है ना, ओकार है, ओकारः अस्ति, अतः अत्र किं भविष्यति? नकारः अत्र न भविष्यति। तर्हि कुर्वति, कुर्वत्यौ, कुर्वत्यः, यथा नदी, नद्यौ, नद्यः। गच्छन्ति मध्ये गच्छ धातु पश्यामः, गच्छति, छकारः अस्ति, ह्रस्वकारः, अतः गच्छन्ति। पठति, पठन्ति, लिखति, लिखन्ति, खादति, खादन्ति। किन्तु करोति इति किम् अस्ति? ओकारः, अतः कुर्वति। पुल्लिंगे किं? पुल्लिंगे कुर्वन् भविष्यति। पुल्लिंगे तु तथैव, पुल्लिंगे समस्या नास्ति, पुल्लिंगे तु कुर्वन्, पठन्, हसन्, गच्छन्, खादन्, पिबन्, तत्र समस्या नास्ति। अयं नियमः स्त्रीलिङ्गे, स्त्रीलिङ्गस्य कृते अस्ति। पठन्ति इत्युक्ते पठनकाले, तथैव अत्र प्रयोगः अस्ति, छात्रा पठन्ति, लिखति, छात्रे पठन्त्यौ लिखतः, छात्राः पठन्त्यः लिखन्ति न। बाला लिखन्ति, शृणोति, बाले लिखन्त्यौ शृणुतः, बालाः लिखन्त्यः शृण्वन्ति। रङ्गा महोदय, भवान् वदतु वाक्यम्। बाला लिखन्ति, गायति, बाले लिखन्तौ गायतः, बालाः लिखन्त्यः गायन्ति। अस्तु, सम्यक्। गायत्री चौधरी महोदय। महिला गायन्ति चलति, महिले गायन्त्यौ चलतः,
महिलाः गायन्त्यः चलन्ति। शोभनम्। अग्रे अमृतेश्वरी महोदय। बालिका एवं रमन्ति श्लोकां पठति। आम् सम्यक् एव। धापु चौधरी शीघ्रं शीघ्रं वदन्तु। आम् महोदय। बालिका लिखन्ति लिखन्ति पठति। बालिका लिखन्ति पठति। अस्तु। रमा महोदय। पुत्री पुत्री पठन्ति दूरदर्शनं दर्शयति। पठन्ति दूरदर्शनं पश्यति। पश्यति पश्यति। मीना महोदय। युवकः श्लोकं स्मरन्। युवकः अस्ति यतः स्मरन्। युवती करोति। युवती श्लोकं स्मरन्ति श्लोकं स्मरन्ति लिखति। लिखति गायति स्मरति। स्मरन्ति अपि स्मरति न पठति। श्लोकं स्मरन्ति पठति। श्लोकं स्मरन्ति लिखति। श्लोकं स्मरन्ति गायति। अनिमा साहू महोदय। किम? सा विद्यालयं गच्छन्ति पयोहिमं खादति। अस्तु। अरुन्धति बनर्जी महोदय। माता जपन्ति अटति। मातरौ जपन्तौ अटतः। जपन्त्यौ जपन्त्यौ अटतः। मातरः जपन्त्यः अटन्ति। गीता महोदय। भगिनी पिबन्ति पश्यति। भगिन्यौ पिबन्त्यो पश्यतः। भगिन्यः पिबन्त्यः पश्यति। विवेक चिंतन महोदय। रमा यात्रा कुर्वन्ति पुस्तकं पठति। यात्रां कुर्वन्ति पुस्तकं पठति। अस्तु। चलतु तर्हि शान्तिमन्त्रम् उक्त्वा विरमामः। अनन्तरं कस्यापि कोऽपि प्रश्नः अस्ति चेत् समाधानं भविष्यति। ॐ सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। धन्यवादः। पुनर्मिलामः। नमो नमः। नमो नमः। धन्यवादः। तर्हि श्वः बौद्धिकसत्रं भविष्यति। अतः भवन्तः